परिणो रुद्रस्य हेतिर्विनक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्यस्तनुष्वमीढ्वस्तोकाय तनयाय मृडय स्तुहि श्रुतं कर्तसदयुवाणं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवाणो अन्यन्ते अस्मिन्निव पन्तु सेनाः मेढुस्तव शिवतमः शिवो नः सुमना भव परमे वृक्षायुधन्निदाय कृत्तिं वसान आचर पिनाकं बिभ्रता गहि अर्हन् विवर्षितायकानि धन्व अर्हन् निष्कंयदतं विश्वरूपम् अर्हन् निदन्दयसे विश्वमभुवम् न वा ओजीयो रुद्रस्त्वदस्ति त्वमग्ने रुद्रो असुरो महोदिवस्त्वगुं शर्धो मारुतं पृक्षयीषिषे त्वं वादैररुणैर्याजिरङ्गयस्त्वं भूषा विदधः पासिरुत्मनः आवो राजाणमध्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्विरन्यरूपमवसे गृणध्वम् हरिः ॐ।